ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। रत्नप्रदीपविशदीकृतसौधमध्ये मुक्तस्मिकर्तमणिरञ्जित हेममञ्जे शुद्धक्रियासुरवधूकलिलोपचारै उत्तिष्ठ सुन्दर गणनायक सुप्रभातम्। पीताम्बरनमृतिदेन मतङ्गकन्या वक्षोज चन्दनममेन भुजान्तरेण कण्ठेन लग्नतिलकेन च पुष्पतल्पात् उत्तिष्ठ सुन्दर गणनायक सुप्रभातम्। वीणामृतङ्गपनवादि विचित्रवाद्यै गायन्ति नागललनास्तव पुण्यकीर्तिम् शृण्वन्निदं मधुरगीतममन्तहर्षः उत्तिष्ठ सुन्दर गणनायक सुप्रभातम्। सप्तर्षयस्य रचनिर्मधुकैटभारी इन्द्रादिदेवनिकरः सनकारयश्च कङ्क्षन्ति दर्शनमनन्यदया प्रसन्नाः उत्तिष्ठ सुन्दर गणनायक सुप्रभातम्। वेदाः सबोपनिषग्निकरेण मुर्गाः ब्रह्मा प्रणम्य शिरसा परमेष्टि मुख्यैः भक्त्या स्तुवन्ति कृतकेतरवाञ्छितैस्त्वाम् उत्तिष्ठ सुन्दर गणनायक सुप्रभातम्। अत्युन्नतो दिववनो वृषभक्तपुद्मान् श्रेतस्थुरङ्गमवतिष्णवगस्य पृष्णा त्वद्दर्शनाय परतां विनकेन तिष्ठन् उत्तिष्ठ सुन्दर गणनायक सुप्रभातम्। उत्तीव्यतां नवधृतै विगन्धतैलैः धृत्वा सुवर्णकलितान् कवयः प्रदीपान् वाञ्छन्ति चानुतुरमण्डलमीक्षितं त्वाम् उत्तिष्ठ सुन्दर गणनायक सुप्रभातम्। आहृद्य पुण्यसलिलानि दीनदेभ्यः रत्नाभिषेककलशैर्विधिना विधिभ्यः काङ्क्षन्ति देवमभिषेचयितुं वहाद्रम् उत्तिष्ठ सुन्दर गणनायक सुप्रभातम्। पीताम्बराणि विविधानि विभूषणानि यज्ञोपवीतमनघं हरिचन्दनं च आदाय भाग्यमखिलां सभमण्डनारम् उत्तिष्ठ सुन्दर गणनायक सुप्रभातम्। दत्त्वा भयो मधुघृतं मधरं च सत्त्वम् प्रातस्तपाप्यवहराय हिरण्यपातैः सञ्चायिने विनयिनस्तव सूतवर्याः उत्तिष्ठ सुन्दर गणनायक सुप्रभातम्। भागीरथी जलविहार कुतूहलाय दिक्कुञ्जराष्टक समावृत पार्श्वकाय। शैलेन्द्र जाग्र निज पुण्य जलाधिकाय उत्तिष्ठ सुन्दर गणनायक सुप्रभातम्। मन्दार बृन्द हृदयाम्बुज भास्करस्य मन्दार मूलमणिपीठ सुखस्थितस्य ईव्रादिसेवि जनमण्डल मण्डितस्य स्वानन्द बद्गणपते तव सुप्रभातम्। कैलासशैलमणिमोदकरं प्रसादम् शूलाढ्यमध्यगदकम्पकमूलशायम् भक्तो व्रजस्य निखिलस्य च मुक्तिदायिन् विघ्नं विनायक विभोस्तव सुप्रभातम्। त्रय्यन्त भागमृत सागर सारमूर्ते वाराणसीपतिपनिष्ठुत पुण्यकीर्ते वाञ्छानिकञ्जदलित भक्तजनैष्टपूर्ते भामोदुकल्भिरकराग्रक सुप्रभातम्। स्वानन्द पुण्यनगरेण वरत्नसौधे सिंहासने प्रियमधुविधिवेश्य पार्श्वे जावालिकाश्यप मतङ्गमुखैर्मुनीन्दैः पट्टाभिषिक्त गणनायक सुप्रभातम्। वैकुण्ठ पद्म भव विचिक चामरस्याः सूत्रामचारिक निदात भवारणस्य कुम्भोदरेण धृतपाद सरोरुहस्य भद्रासनस्य नृपतेस्तव सुप्रभातम्। क्षीराम्बुदौ श्रुतिगणः कमलेतिभीष्टा पूर्वांस काश्यप मुनिर्निज पर्णकुड्या स्वानन्द राज्य सदनेषु वातां मुनीन्द्राः त्वां भोजयामि सतधास्तव सुप्रभातम्। श्रीसुन्दरेश कविकीर्तित सुप्रभातम् एतत् पठन्ति सचिवाः परया च भक्त्याः सम्प्राप्य सर्वमभिवाञ्छितमत्र लोके ईव्यन्ति मास वैभो वरराजधान्या। इति श्रीगणपति सुप्रभातं सम्पूर्णम्। శ్రీ గణపతి సహస్రనామ స్తోత్రం. ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदंष्ट्रो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननायकः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमप्रमोद आनन्दो सुरानन्दो मदोत्कटः हेरम्बस्यम्बरस्यम्बु लम्बकर्णो महाबलः नन्दनालम्पटो भीमः मेघनादो गणञ्जयः विनायको विरूपाक्षो धीरः शूरो वरप्रदः महागणपतिर्बुद्धिप्रियो क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्षो उमापुत्रो घनासनः कुमारगुरु ईशानपुत्रो मूषकवाहनः सिद्धिप्रदः सिद्धिपतिः सिद्धिः सिद्धिनायकः विघ्नोत्तुङ्गभुजो सिंहवाहनो मोहिनीप्रियः कटिकण्ठो राजपुत्रस्य कलः संमितामितः कूष्माण्डगणसम्भूत। दुर्जयो दुर्जयो जयः। भूपतिर्भुवनेशश्च भूतानां पतिरव्ययः। विश्वकर्ता विश्वमुख विश्वरूपो निधिर्गृणः। कविः कवीनां वृषभो ब्रह्मण्यो ब्रह्मणस्पतिः। ज्येष्ठराजो निधिपतिः निधिप्रियपतिप्रियः। हिरण्मयपुरान्तस्थो सूर्यमण्डलमध्यगः। कराहतिध्वस्तसिन्धुसलिलोपूषदन्तभित्। उमाङ्गकेळिकुतुकी मुक्तिदः कुलपालकः। किरीटी कुण्डलीहारी वनमाली मनोमयः। वैमुख्यहतदृश्य श्रीपादाहत्याजिदक्षितः। सद्यो जातः स्वर्णभुजः मेखली दुर्निमित्तहृत्। दुःस्वप्नहृत्प्रहसनो गुणिनादप्रतिष्ठितः। सुरूपः सर्वनेत्राधिवासो वीरासनाश्रयः। पीताम्बरः खड्गधरो खण्डेन्दुकृतशेखरः। चित्राङ्गश्यामदशनो फालचन्द्रश्चतुर्भुजः। योगाधिपो तारकस्थो पुरुषो गजकर्णकः। गणाधिराजो विजयस्थिरो गणपतिः ध्वजी। देवदेव स्मर प्राणदीपको वायुकीलकः। विपश्चिद्वरदो नादो नादभिन्नबलाहकः। वराहवदनो मृत्युञ्जयो व्याघ्राजिनाम्बरः। इच्छाशक्तिधरो देवत्राता दैत्यविमर्दनः। शम्भुवक्त्रोद्भवः शम्भुः कोपघ्नः शम्भुहास्यभूः। शम्भुतेजा शिवाशोकहारी गौरी सुखावहः। उमाङ्गमलजो गौरी तेजो भूस्वर्धुनी भवः। यज्ञकायो महानानो गिरिवर्षसुभाननः। सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुपृचितिः। ब्रह्माण्डकुम्भचिद्व्योम पालः सत्यशिरोरुहः। जगज्जन्मलयोन्मेष निमेषोऽग्न्यर्कसोमदृक्। गिरीन्द्रैकरदो धर्मः धर्मिष्ठो सामबृंहितः। ग्रहर्षदशनो वाणी जिह्वो वासवनासिकः। कुलाचलांस सोमार्कघण्टो रुद्रशिरोधरः। नदीनदभुजः सर्पाङ्गुलिको तारकानकः। भ्रूमध्यसंस्थितकरो ब्रह्मविद्यामदोत्कटः। व्योमनाभः श्रीहृदयो मेरुप्रष्ठोर्नवोदरः। कुक्षिस्तयक्षगन्धर्वरक्ष किन्नरमानुषः। पृथ्वीकटिसृष्टिलिङ्गः शैलोरूदग्रजानुकः। पाताळजङ्घो मुनिपत्कालाङ्गुष्ठत्रयीतनुः। ज्योतिर्मण्डललाङ्गूलः हृदयालाननिश्चलः। हृत्पद्मकर्णिकाशायी वियत्केळी सरोरुहः। सद्भक्तध्याननिगलो पूजावारिनिवारितः। प्रतापी काश्यपसुतः गणपो विटपी बली। यशस्वी धार्मिकः स्वोजा प्रमदा प्रमथेश्वरः। चिन्तामणिद्वीपपतिः कल्पद्रुमवनालयः। रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः। तीव्रो शिरोधृतपदः ज्वालिनी मौलिलालितः। नन्दानन्दितपीठश्रीभोगदाभूषितासनः। सकामदायिनी पीठस्फुरदुग्रासनाश्रयः। तेजोवति शिरोरत्नः सत्या नित्यवतंसितः। सविघ्ननाशिनी पीठः सर्वशक्त्याम्बुजालयः। लिपिपद्मासनाधारो वह्निधामत्रयालयः। उन्नतप्रपदो गूढगुल्फसंवृतपाष्णिकः। क्लीनजङ्घश्लिष्टजानुः स्थूलो रूप्रोन्नमत्कटिः। भग्नवामरदस्तुङ्गदक्षिणदन्तो महाहनुः। ह्रस्वनेत्रत्रयः शूर्पकर्णो निबिडमस्तकः। स्तम्भकाकारकुम्भाग्रो रत्नमौळ्य। सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान्। सर्पकोटीरकटको सर्पग्रैवेयकाङ्गदः। सर्पकक्षोदराबन्धो सर्पराजोत्तरीयकः। रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः। रक्तेक्षणो रक्तकरो रक्तताल्गोष्ठपल्लवः। श्वेतश्वेताम्बरधरो श्वेतमाल्यविभूषणः। श्वेतातपत्ररुचिरः श्वेतचामरवीजितः। सर्वावयवसम्पूर्णः सर्वलक्षणलक्षिता। सर्वाभरणभूषाढ्यः सर्वशोभासमन्वितः। सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणः। सर्वदैककरस्याजी बीजपूरगदाधरः। इक्षुचापदः शूली चक्रपाणि सरोजभृत्। पासी धृतोत्पलस्याली मञ्जरी भृतु स्वदन्तभृत्। कल्पवल्लीधरो विश्रुभयदैककरो वशी। अक्षमालाधरो ज्ञानमुद्रावान्मुद्गरायुधः। पूर्णपात्री कम्बुधरो विधूतारि समूहकः। मातुलुङ्गधरो चूतकलिकाभृत्कुठारवा। पुष्करस्थः स्वर्णघटी पूर्णरत्नाभिवर्षकः। भारती सुन्दरीनाथ विनायकरतिप्रियः। महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोहरः। रमा रमेश पूर्वाङ्गः दक्षिणो मा महेश्वरः। महीवराह वामाङ्गरतिकन्दर्प पश्चिमः। आमोदमोद जननः सप्रमोद प्रमोदनः। समेधित समृद्धः श्री बुद्धिसिद्धि प्रवर्तकः। दत्त सौमुख्य सुमुखः कान्तिकन्दलिताश्रयः। मदनावत्याश्रिताङ्घ्रीकृत वैमुख्य दुर्मुखः। विघ्न सम्पल्लतोपघ्नः सदो निद्रमदद्रवः। विघ्नकृन्निघ्नचरणो द्राविणी शक्ति सत्कृतः। तीव्रा प्रसन्न नयनो ज्वालिनी पालन्तकदृक्। मोहिनी मोहनो भोगदायिनी कान्तिमण्डितः। कामिनी कान्तवक्त्रस्त्रिरधिष्ठितः वसुन्धरः। वसुधारा मनोमोदा महाशङ्खनिधि प्रभुः। नमद्वसुमती मौळि महापद्मनिधि प्रभुः। सर्वसद्गुरु संसेव्य शोचिष्केश हृदाश्रयः। ईशानमूर्धा देवेन्द्रः शिखः पवननन्दनः। उग्रः प्रत्यग्रनयनो दिव्यास्त्राणां प्रयोगवान्। ऐरावतादि सर्वाशा वारणावरणप्रियः। वज्राद्यस्त्रपरीवारो गणचण्डमाश्रयः। जयो जय परीवारो विजयो विजयावहः। अजिताजितपादाब्जः नित्या नित्यवतंसितः। विलासिनी कृतोल्लासः सौण्डी सौन्दर्यमण्डितः। अनन्तानन्त सुखदः सुमङ्गल सुमङ्गलः। इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति निषेवितः। सुभगा संसितपदः ललिता ललिताश्रयः। कामिनी कामनः कामः मानिनी केशिलालितः। सरस्वत्याश्रयो गौरी नन्दनः श्रीनिकेतनः। गुरुगुप्तपदो वाचा सिद्धो वागीश्वरेश्वरः। नलिनी कामुको वामा रामा ज्येष्ठा मनोरमः। रौद्री मुद्रितपादाब्जः पुंबीजस्तुङ्गशक्तिकः। विश्वादिजननत्राणः स्वाहा शक्तिः सकीलकः। अमृताब्धिकृतावासः मदघूर्णितलोचनः। उच्छिष्टगण उच्छिष्ट गणेशो गणनायकः। सार्वकालिक संसिद्धिः नित्यशैव दिगम्बरः। अनपायोऽनन्तदृष्टिरप्रमेयो जरामरः। अनाविलो प्रतिरथो अच्युतो अमृताक्षरः। अप्रतर्क्योक्षयो। बलज्ञो व्यक्तलक्षणः। आधारपीठ आधार आधाराधेयवर्जितः। आखुवाहन केत्वासा पूरकाखुमहारणः। इक्षुसागरमध्यस्थः इक्षुभक्षणलालसः। इक्षुचापातिरेकश्री इक्षुचापनिषेवितः। इन्द्रगोपसमानश्री इन्द्रनीलसमज्जितिः। इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः। इन्द्रप्रिय इडाभाग इडादामेन्दिराप्रियः। इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः। ईशानमौलिरीशान ईशानसुत ईसगः। ईषणत्रयकल्पान्तः ईहा मात्रविवर्जितः। उपेन्द्र उडुभृन्मौलिरुडेरकबलिप्रियः। उन्नतासन उत्तुङ्ग उदरस्त्रिदशाग्रणीः। ऊर्जस्वानुज्वलतनुः ऊहापोह दुरासदः। ऋग्यजुस्साम सम्भूति बुद्धिसिद्धिप्रवर्तकः। ऋजुचित्तैकसुलभः ऋणत्रय विमोचनः। स्वभक्तविघ्ननाशश्च सुरद्विच्चक्तिलोपकृत्। विमुखार्चानां लुप्तश्रीलूता विस्फोटनाशनः। एकारपीठमध्यस्थ एकपादकृतासनः। एजिताखिल दैत्यश्री एजिताखिल संशयः। ऐश्वर्यनिधिरैश्वर्य ऐहिकामुष्मिकप्रदः। ऐरम्मदसमोन्मेष ऐरावत विभाननः। ओङ्कारवाच्य ओङ्कार ओजस्वानोषधीपतिः। औदार्यनिधिरौद्धत्य दुर्य औन्नत्य विग्रहः। सुरनागानामङ्कुशश्च सुरविद्विषामङ्कुशः। आसमस्तविसर्गान्तपादेषु परिकीर्तितः। कमण्डलुधरः कल्पो कपर्दी कलभाननः। कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः। कदम्बकोरकाकारो कूष्माण्डगणनायकः। कारुण्यदेहः कपिलः कथकोकटिसूत्रभृत्। खर्वो खड्गप्रियो खड्गी खातान्तस्थोऽखनिर्मलः। खर्वाटशृङ्गनिलयो खट्वाङ्गी खदुरासदः। गणाढ्यो गहनो गम्यो गद्यपद्यसुधार्णवः। गद्यगानप्रियो गर्जः गीतगीर्वाणपूर्वजः। गुह्याचाररतो गुह्य गुहागमनिरूपितः। गुहाशयो गुहाभिस्थो गुरुगम्यो गुरोर्गुरुः। घण्टागर्घरिकामाली घण्टकुम्भो घटोदरः। चण्डश्चण्डीश्वरश्चण्डी चण्डेशश्चण्डविक्रमः। चराचरपिता चिन्तामणिचर्वणलालसः। छन्दश्छन्दो वपुश्छन्द दुर्लक्षो छन्दविग्रहः। जगद्यो निर्जगत्साक्षी जगदीशो जगन्मयः। जपो जपपरो जप्यो जिह्वा सिंहासनप्रभुः। जलज्जल्लोलसद्दान झङ्कारि भ्रमराकुलः। टङ्कारस्पार संरावानुकारि मणिनूपुरः। तापत्रय निवारी च सर्वमन्त्रैकसिद्धिदः। डिण्डिमुण्डो डाकिनीशो डामरो डिण्डिमप्रियः। ढक्कानिनादमुदितो डौको डुण्डिविनायकः। तत्त्वानां परमस्तत्त्वज्ञेयो तत्त्वनिरूपितः। तारकान्तरसंस्थानस्तारकस्तारकान्तकः। स्थाणुस्ताणप्रियस्तातास्तावरो जङ्गमो जगत्। दक्षयज्ञप्रमथनो दाता दानवमोहनः। दयावान् दिव्यविभवो दण्डहृद्दण्डनायकः। दन्तप्रभिन्ना भ्रमलो दैत्यवारणदारणः। दंश्रालग्नद्विपघटो देवार्धमृगजाकृतिः। धनधान्यप्रतिर्धन्यो धनदो धरणीधरः। ध्यानैकरूपधरो। प्रकटो ध्येयः ध्यानो ध्यानपरायणः। नन्द्यो नन्दिप्रियो नादो नदमध्यप्रतिष्ठितः। निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः। परं व्योम परं धाम परमात्मा परं पदः। पूर्णानन्दो परानन्दो पुराणपुरुषोत्तमः। पद्मप्रसन्ननयनो प्रणताज्ञानमोचनः। प्रमाणप्रत्ययातीतो प्रणतात्रिनिवारणः। फलहस्तोपणिपतिः प्रेत्कारपणितप्रियः। बाणार्चिताङ्घ्रियुगलो बाणकेळिकुतूहली। ब्रह्मा ब्रह्मार्चितपदो ब्रह्मचारी बृहस्पतिः। बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः। बृहनादाग्रचीत्कारो ब्रह्माण्डावळिमेखलः। भ्रूक्षेपदत्तलक्ष्मीकः भर्गो भद्रो भयापहः। भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः। भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः। मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तमनोरमः। मेखलावान् मन्दगतिः मतिमत्कमलेक्षणः। महाबलो महावीरो महाप्राणमहामनाः। यज्ञो यज्ञपतिर्यज्ञगोप्ता यज्ञफलप्रदः। यशस्करो योगगम्यो याज्ञिको याजकप्रियः। रसो रसप्रियो रस्यो रञ्जको रावणार्चितः। रक्षो रक्षाकरो रत्नगर्भो राज्यसुखप्रदः। लक्ष्यो लक्ष्यप्रदो लक्ष्यो लयस्थो लड्डुकप्रियः। लास्यप्रियो लास्यपदो लाभकृल्लोकविश्रुतः। वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः। विकर्ता विश्वतश्चक्षुः विधाता विश्वतोमुखः। वामदेवो विश्वनेता वज्री वज्रनिवारणः। विश्वबन्धन विष्कम्भधारो विश्वामरप्रभुः। शब्दब्रह्माशमप्राप्तो शम्भुशक्तिगणेश्वरः। शास्ता शिखाग्रनिलयो शरण्यो शिखरीश्वरः। षड्ऋतुकुसुमस्रग्वी षडधारो षडक्षरः। संसारवैद्य सर्वज्ञो सर्वभेषजभेषजः। सृष्टिस्थितिलयक्रीडः सुरकुञ्जरभेदनः। सिन्दूरितमहाकुम्भ सदसद्व्यक्तिदायकः। साक्षी समुद्रमदनो स्वसंवेद्यः स्वदक्षिणः। स्वतन्त्रः सत्यसङ्कल्पः सामगानरतः सुखी। हंसो हस्ति पिशाचीसो हवनो हव्यकव्यभुक्। हव्यो हृतप्रियो हर्षो हृल्लेखा मन्त्रमध्यगः। क्षेत्राधिपो क्षमा भर्ता क्षमा परपरायणः। क्षिप्रक्षेमकरो क्षेमानन्दो क्षोणिसुरद्रुमः। धर्मप्रदोर्धदः कामदाता सौभाग्यवर्धनः। विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः। अभिरूप्यकरो वीरः श्रीप्रदो विजयप्रदः। सर्ववस्यकरो गर्भदोषघ्नो पुत्रपौत्रदः। मेधादो कीर्तिदः शोकहारी दौर्भाग्यनाशनः। प्रतिवादिमुखस्तम्भः दुष्टचित्तप्रसादनः। पराभिचारशमनः दुःखभञ्जनकारकः। लवस्त्रुटिः निमेषो घटिमुहूर्तकः। प्रहरश्च दिवानक्तः अहोरात्र अहर्निशः। पक्षो मासायनो वर्षा युगः कल्पो महालयः। राशिस्तारातिथिरोग्यः वारः कर्ण अंशकः। लग्नो होरा कालचक्रो मेरुः सप्तर्षयः ध्रुवः। राहुर्मन्दः कविर्जीवः बुधो भौमस्य रविः। कालो सृष्टिस्थितिर्विश्वो स्थावरो जङ्गमो जगत्। भूरद्भ्योऽग्निमरुद्व्योमा अहङ्कृत्प्रकृतिः पुमान्। विष्णुः शिवो रुद्ररीशशक्तिः सदाशिवः। त्रिदशाः पितरः सिद्धाः यक्षाः रक्षाश्च किन्नराः। साध्या विद्याधरा भूता मनुष्याः पशवः खलाः। समुद्राः सरिताः शैलाः भूतो भव्यो भवोद्भवः। साङ्ख्यो पाताञ्जलो योगः पुराणश्च श्रुतिस्मृतिः। वेदाङ्गश्च सदाचारः मीमांसा न्यायविस्तरः। आयुर्वेद धनुर्वेद गान्धर्वो काव्यनाटकः। वैखानसो भागवतो मानुषो पाञ्चरात्रकः। शैवः पाशुपतः कालमुखो भैरवशासनः। शाक्तो वैनायकः सौरो जैनगूर्हकसंहितः। सदसद्व्यक्तरव्यक्तसचेतनरचेतनः। बन्धो मोक्षसुखो भोगः योगः सत्य अणुर्महत्। स्वस्ति हुं रूप षड्रूप खड्ग भ्रुवो स्वधामयः। स्वाहा रूप श्रौ षड्रूपो वौ षड्रूपो वषण्मयः। ज्ञान विज्ञान आनन्दो बोधः संवित् शमो यमः। एको एकाक्षरो एक एकाक्षरपरायणः। एकाग्रधीरेकवीरो एकानेकस्वरूपधृत्। द्विरूपो द्विभुजो द्व्यक्षो द्विरदो द्विपरक्षकः। द्वैमातुरद्विवदनो द्वन्द्वातीतः द्वयातिगः। त्रिधामा श्रीकरो त्रेता त्रिवर्गफलदायकः। त्रिगुणात्मा त्रिलोकादिस्त्रिशक्तिशस्त्रिलोचनः। चतुर्बाहुश्चतुर्दन्तः चतुरात्मा चतुर्मुखः। चतुर्विधोपायकरो चतुर्विधफलप्रदः। चतुराननसम्प्रीतः चतुर्वर्णाश्रमाश्रयः। चतुर्विधवचो वृत्तिपरिवृत्तिप्रवर्तकः। चतुर्धीपूजनप्रीतो चतुर्धीतिथिसम्भवः। पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्यो पञ्चकृत्यकृत्। पञ्चाधारो पञ्चवर्णो पञ्चाक्षरपरायणः। पञ्चताळः पञ्चकरो पञ्चप्रणवभाविकः। पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः। पञ्चभक्षप्रियो पञ्चबाणो पञ्चशिवात्मकः। षट्कोणपीठ षट्चक्रधामा षड्ग्रन्थिभेदकः। षडध्वध्वान्तविध्वंसी षडङ्गुलमहाह्रदः। षण्मुखो षण्मुखभ्राता षट्चक्रिपरिवारितः। षड्वैरिवर्गविध्वंसी षड्मूरिभयभञ्जनः। षट्तर्कदूर षट्कर्म निरतो षड्रसाश्रयः। सप्तपातालचरणो सप्तद्वीपोरुमण्डितः। सप्तस्वर्लोकमकुटः सप्तसप्तिवरप्रदः। सप्ताङ्गराज्यसुखदः सप्तर्षिमण्डितः। सप्तछन्दोनिधिः सप्तहोता सप्तस्वराश्रयः। सप्ताब्धिकेलितासारः सप्तमातृनिषेवितः। सप्तच्छदामोदः सप्तछन्दो मुखप्रियः। अष्टमूर्ति ध्येयमूर्तिरष्टप्रकृतिकारणः। अष्टाङ्गयोगफलभुक् अष्टपत्राम्बुजासनः। अष्टशक्तिसमृद्धा श्रीरष्टैश्वर्यप्रदायकः। अष्टपीठोपपीठश्रीरष्टमातृसमावृतः। अष्टभैरवसंसेव्यः अष्टवन्द्योऽष्टमूर्तिभृत्। अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यहविप्रियः। नवनागासनाध्यासी नवविध्यनुशासितः। नवद्वारघनाधार नवधारनिकेतनः। नरनारायणस्तुत्यो नवदुर्गानिषेवितः। नवनाथ महानाथो नवनागविभूषणः। नवरत्नविचित्राङ्गः नवशक्तिशिरोधृतः। दशात्मको दशभुजो दशदिक्पतिवन्दितः। दशाध्यायो दशप्राणो दशेन्द्रियनियामकः। दशाक्षरमहामन्त्रो दशाशाव्यापि विग्रहः। एकादशादिरुद्रैस्तुतो एकादशाक्षरः। द्वादशोद्दण्डदोर्दण्डः द्वादशाङ्कनिकेतनः। त्रयोदशविधा भिन्न विश्वे देवाधिदैवतः। चतुर्दशेन्द्रप्रभवो चतुर्दशमनुप्रभुः। चतुर्दशादिविद्याढ्यो चतुर्दश जगत्प्रभुः। साम पञ्चदशो पञ्चदशी सीतांशु निर्मलः। षोडशाधारनिलयो षोडशस्वरमातृकः। षोडशान्तपदावासो षोडशेन्दुकलात्मकः। सप्त सप्तदशी सप्तदश सप्तदशाक्षरः। अष्टादशद्वीपपतिरष्टादश पुराणकृत्। अष्टादलौषधिस्रष्टा अष्टादशमविश्रुतः। अष्टादशलिपिव्यष्टि समष्टिज्ञानकोविदः। एकविंशः पुमान् एकविंशत्यङ्गुलिपल्लवः। चतुर्विंशतितत्त्वात्मा पञ्चविंशाख्यपूरुषः। सप्तविंशतितारेशः सप्तविंशतियोगकृत्। द्वात्रिंशद्भैरवादीश चतुस्त्रिंशन्महाह्रदः। षट्त्रिंशत्तत्त्वसम्भूतरष्टत्रिंशत्कशातनुः। नमदेकोनपञ्चाशन्मरुद्वर्गनिरर्गलः। पञ्चाशद्विष्णुशक्तिशो पञ्चाशन्मातृकालयः। द्विपञ्चाशद्वपुश्रेणीस्त्रिषष्ट्यक्षरसंश्रयः। चतुष्षष्ट्यर्णनिर्णेता चतुष्षष्टिकलानिधिः। चतुष्षष्टिमहासिद्धयोगिनी वृन्दवन्दितः। अष्टषष्टिमहातीर्थक्षेत्रभैरवभावनः। चतुर्नवतिमन्त्रात्मा षण्णवत्यधिकप्रभुः। शतानन्तः शतमखः शतपत्रायते क्षणः। शतानीकः शतधृतः शतधारवरायुधः। सहस्रपत्रनिलयः सहस्रफणिभूषणः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सहस्रनाम संस्तुत्यः सहस्राक्षबलापहः। फणामण्डलसाहस्रफणिराजकृतासनः। दशसाहस्रफणाभृत्फणिराजकृतासनः। अष्टाशीतिसहस्रौघमहर्षिस्तोत्रयन्त्रितः। महाकायो महात्माति चण्डिलश्चेष्टदो रसः। आधारश्च वेदमयो हेरम्बः स्कन्दपूर्वजः। लक्षाधीशप्रियाधारो लक्षाधारमनोमयः। चतुर्लक्षजपप्रीतो चतुर्लक्षप्रकाशितः। चतुराशीतिलक्षाणां जीवानां देहसंस्थितः। कोटिसूर्यप्रतीकाशो कोटिचन्द्रांशु निर्मलः। कोटियज्ञप्रमथनो कोटियज्ञफलप्रदः। शिवा भवाद्यष्टकोटिविनायकधुरन्धरः। सप्तकोटिमहामन्त्रमन्त्रितावयवद्युतिः। त्रयस्त्रिंशत्कोटिसुरश्रेणी प्रणतपादुकः। अनन्तदेवतासेव्यः अनन्तशुभदायकः। अनन्तनामानन्तश्रीरनन्तानन्तसौख्यदः। इति। श्रीगणपतिसहस्रनामस्तोत्रं सम्पूर्णम्। తాంబూలం స్వామి వద్ద తాంబూలం ఉంచండి. పూగీ ఫలసమాయుక్తం నాగవల్లీదళేర్యుతం కర్పూరచూర్ణ సంయుక్తం తాంబూలం ప్రతిగృహ్యతాం ఇది తాంబూలం సమర్పయామి. సువర్ణపుష్పం సచ్చిదానంద విఘ్నేశ పుష్కలాని ధనాని చ భూమ్యాం స్థితాని భగవన్ స్వీకురుష్వ వినాయక ఇది సువర్ణపుష్పం సమర్పయామి.